श्रीपादुकासहस्रं निर्वेदपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्ये पादुकां देवीं प्रपद्ये पादुकां देवीं प्रपद्ये पादुकां देवीं परविद्यामिव स्वयं परविद्यामिव स्वयं परमिद्यामिव स्वयं यामर्पयति दीनानां यामर्पयति दीनानां दयमानो जगद्गुरुः दयमानो जगद्गुरुः अपि जन्मनि पादुके परस्मिन् अनघैः कर्मभिरीदृशो भवेयम् य इमे विनयेन रङ्गभर्तुः समये त्वां पदयोः समर्पयन्ति परिवर्तयिता पितामहादीन् त्वमिवानन्तमसौ वहन्त्यनेह अधुनापि न शौरिपादुके त्वाम् अनघालम्बनम् अभ्युपैति चित्तम् कमलाद्युषिते निधौ निरीहे सुलभे तिष्ठति रङ्गकोशमध्ये त्वयि तत्प्रतिलम्भने स्थितायां परमं विच्छति पादुके मनो मे यद्यप्यहं तरलधीः तव न स्मरेयम् न स्मर्तुमर्हसि कथं भवति स्वयं मे वत्से विहारकुतुकं
वत्से विहारकुतुकम् कलयत्यवस्था कलयत्यवस्था का नाम केशवपदावनी का नाम केशवपदावनी वत्सलायाः वत्सलायाः मातर्मुकुन्दकरुणामपि मातर्मुकुन्दकरुणामपि निह्नुवानात् निह्नुवानात् किं वा परं किमपि किं वा परं किमपि गिल्बिषतो मदीयात् किल्बिषतो मदीयात् गाढं गृहीतचरणा गाढं गृहीतचरणा गमनापदेशात् तत्प्रेरणप्रणयिनी तव चेन्नलीला तव चेन्नलीला क्षीभासि काञ्चनपदावनी कैटभारेः पादारविन्दमकरन्द निषेवणेन देवी ध्वन्तिकजुषः कथमन्यथा मे दीनाक्षराणि न शृणोषि दीनाक्षराणि न शृणोषि दयाधिका त्वं मातस्त्वदर्पितभरस्य मुकुन्दपादे भद्रेतराणि यदि नाम भवन्ति भूयः कीर्तिः प्रपन्न परिरक्षणदीक्षितायाः किं न त्रपेत तव काञ्चनपादरक्षे दौवारिकद्विरसन प्रबलान्तरायैः दूये पदावनी दुराट्यबिलप्रवेशैः
दुराड्यबिलप्रवेशैः तद्रङ्गधामनिरपाय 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 धनोत्तरायाम् धनोत्तरायां त्वय्येव विश्रमयमंशु त्वय्येव विश्रमयमंशु मनोरथं मे मनोरथं मे व्यामुह्यताम् व्यामुह्यतां त्रिविधतापमये निदाघे त्रिविधतापमये निधाघे मायाविशेषजनितासु मायाविशेषजनितासु मरीचिकासु संस्पृष्टशौरिचरणा संस्पृष्टशौरिचरणा चरणावनित्वं स्थेया स्वयं भवसि नश्चर मे पुमर्थे कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।